ओम भुव ओम स्व ओम नमस्ते रुद्रमान्यवतोदघवे नमः बाहुव्यामुदते नमः जाते ऋषिवादनो रघोरा पापकासने दयानसन्वा गिरिसन्दाभिजागसे जामिघोङ्गिरिसन्दहस्ते विवर्गस्तभे शिवाङ्गी त्राङ्गुरुमाहि गुंसे हे पुरुघं जगतः शिवेन वचसा त्वा गिरिसा च वदामसे यथा नः सुमना सदा देवोता प्रथमो देव्यो विगगाहि श्रवाजं भयं श्रवाचुदाधान्यो धराचे हे परासुवासोस्ताम्रो वरुणवतवरो सुमङ्गलः जय जय नकुन्द्राभितो दक्षिसिताः मेघाङ्गेडये महे वसोज वस्रपति नीलग्रीपो विलोहितः उदयनाङ्गो बादृषण्णदृषण्णुदाहार्जदृष्टो मिटयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्ष अतो जयसमानो हन्तेभ्यो करन् नमः ब्रह्मञ्च धन्वनस्तुयो राज्ञोर्जामाजास्तते हस्तगवापराता भगवो वपावचन्दनो कप्रतिनो विसल्यो बाणवा आवश्यक गंगते जाते तिर्मे दुष्टमहस्ते बभूवते धनो तयास्मान् परिते धन्वनो हे तिरसमान् मिणत विश्वतः तो युवारे स्मनिदेहितं मा अवदत्य धनुष्टगों सहस्राक्षसते कुले निसल्यानां मुखासिभो न सुमनाभो नमस्तायुधाया नाथदाय स्नभयो भाव्या मुदते नमो भाव्यान्तवदन्वने मानो महान्तमुतमानो अर्भगं मानो पदे पितरं बोधमातरमानः प्रियासन् बोधरीरिका मानस्तोगे तनये मानायुहिमानो गोकमानो स्वे गुरीरिका मानो वीर नोपधिरभिमन्तः ततवाहवामहे नमो हिरण्यबाहवे सैनानेति साञ्चपतये नमो नमो विषेभ्यो हरिकेशेभ्यः वसूनां पतये नमो नमो स्वेञ्जरातुके मतीनां पतये नमो नमो हरिकेशायोपवेदने पुष्टानां पतये नमो नमो वलुष्याय व्याधिनेनानां पतये नमो नमो भवसहेते जगतां मोर्द्रायादायिने चैत्राणां पतये नमो नमः सूताय हन्देवनानां पतये नमो नमो रोहितास्पते विषाणां पतये नमो नमो भुवन्ते पार्वितायोगदीनां पतये नमो नमो मन्त्रिणे वाणिजाक्षाणां पतये नमो भोगाय ग्रन्थते पतीनां पतये नमो नमः कृष्णाय दयाधावतेस्नां पतये नमो नमः सहमानाय व्याधिनीनां पतये नमो नमो अनं ते नमो नमो चेरवे प्रचरायारण्यानां पतये नमो नमो पञ्चते परिपञ्चते स्थायोनां पतये नमो नमो निखङ्गिन युगतिपते तस्क्राणां पतये नमो नमो श्रीकाय भोजिकांशोषधां पतये नमो नमो श्रीमद्भ्योविन्दानां पतये नमः नमो शनेकिने गिरिचराकुलुञ्चानां पतये नमो नमः कुमुद्भ्योधनवाय विश्वो नमो नमः आतनवानेभ्यः प्रतिदाने विश्वो आयच्छद्भ्यो विश्वो नमो नमो विश्वभ्यो विश्वो नमो नमः सुभ्योदार विश्वो नमो नमः शयानेभ्यः आसीने विश्वो नमो नमः सभाभ्यः सभापति विश्वो नमो नमः स्वयंभ्यो सपति विश्वो नमो नमः व्याधिनेभ्यो विवेदन्ति विश्वो नमो नमः गणाविष्णुमति विश्वो नमो नमः गणेभ्यो गणपति विश्वो नमो राधेभ्यो व्रातपति विश्वो नमो नमः गसेभ्यो गसपति विश्वो नमो नमः विरूपेभ्यो विस्तरूपे विश्वो नमो नमः सैनाभ्यः सैना विश्वो नमो नमः रथेभ्यो रथे विश्वो नमो नमः चितेभ्यः संकृति विश्वो नमो नमः मोद्भ्योर्भगे विश्वो नमः नमः चोदगारे विश्वो नमो नमः विश्वो नमो नमो निगादेभ्यः वंशे विश्वो नमो नमः सुनिभ्यो मृग विश्वो नमो नमः सुभ्यः सुपति विश्वो नमो नमः वायुराज नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय स्थिगण्डाय कपतिनेर्भुजगेशाय च नमः सहस्राक्षाय सुन्दे नमो गिरिश्याय विष्टाय नमो मेघुषमाय चेकमते च नमः अश्वाय च वामनाय प्रियते च वर्गीयसे च नमो वृदास्पते च नमो ज्ञाय च प्रथमाय च नमः स्वेचाजराय च नमः श्रीज्ञाय च सेभ्याय च नमः उर्म्याय च वसुन्याय च नमो नादेयाय च देव्याय च नमः ज्येष्ठाय च निष्ठाय च नमः पुरोजाय च परिजाय च नमः मध्यमाय च बलवाय च नमो जगन्याय विजयाय च नमः सोभ्याय च विजयाय च नमो जाम्याय शेम्याय च नमः श्लोक्याय च वसुन्याय च नमः ज्ञाय नमो मन्याय विक्षाय च नमः सर्वाय विश्वाय च नमः सुखेनाय च उदाय च नमः सूराय च उभेदिने च नमो बिलमिने च कवचिने च नमो वरमिने च मरोधिने च नमः सुधाय सुधाय दुभ्याय च अरण्याय च नमो दक्षिणाय च प्रविशाय च नमो निखङ्गिने च कोटिमते नमः तीक्ष्णे गवे च जने च नमः स्वायुधाय धनुवने च नमः हस्तत्याय च नमः काट्याय च दीप्याय च नमः गोल्याय च सुरस्याय च नमो नादेयाय च वसन्ताय च नमः गोप्याय च वट्याय च नमः विद्याय च तप्याय च नमः मेघ्याय च वृद्ध्याय च नमः वर्ग्याय च वर्ग्याय च नमः वात्याय च रेक्म्याय वासव्याय च वास्तवाय च नमः सोमाय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपते नमः उराय च भीमाय च नमः ग्रेवधाय च दूरयाय च नमः चेभ्यो हरिकेशेभ्यो नमः
साराय नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय शिवधराय च नमः वार्जाय च वार्जाय च नमः भद्रनाय च उत्तरनाय च मतीर्थाय च गोल्याय च नमः शिवाय च वेण्याय च नमः सिकत्याय च प्रभाजाय च नमः किकुंसलाय च क्षणाय नमः कपदिने च पुरुषते च नमः रण्याय च प्रत्याय च नमः वर्ज्याय च गोष्ठ्याय नमः केशाय च नमः दिने निवेद्याय च नमः काट्याय च वर्ष्याय च नमः सुख्याय च त्याय च नमः भागुसप्याय च नलोप्याय च उरप्याय च नमः उर्व्याय च सुरव्याय च नमः राज मुद्राय च नमः धूमाजाभिनते च नमः किदते च प्रकिदते च नमः नमो नमः देवानां हृदयेभ्यो नमः विष्णुमत्केभ्यो नमः देव्याद्रापे अन्धसस्पते दरिद्रनीललोहिता आसां प्रजानां मेघां वसूनां भेर्माङ्गो मोचनः किञ्च माद्रातपसेकपदिने च यद्वीरा प्रवरामहे मते जता समसतिपदे चतुपदे विश्वाम्बुष्टग्रामेऽस्मिन् नातुरां मा जातिर्शिवादनो शिवा विश्वाहा वेगजी शिवत्सवेगजी दयानो मृडजी पसे पैनो सहित्रिपिणतु परितेकशतुमतिरगायोः अवस्थिरामगवद्भ्यस्तनुगा मीठ वस्तो गायतनया मिडा मीठ समसिवतपसिवो ना सुमना भवप्रमे विचार जनता कृत्यं प्रसान आचर विनागम ताकहि विकीर्त विलोतमस्ते अस्तु भगवान् जासे साद्रगुं एतिमुस्मिन्दाः साद्राय ससो भावस्तवा हेतयता सामी सानो भवराजेना मुखाकृतिया संख्याता साद्रां चेतादे भूम्यामा देघागुं सतयोजने वदन् वान्दमसे अस्मिन् महत्तरन्ते भवादे देघागुं सहस्रयोजने वदन वान्दमसे निर्ग्रीवास्ति गण्ठाद्मुक्तावशदाः देघागुं सहस्रयोजने वदन वान्दमसे निर्ग्रीवास्ति गण्ठाः सर्वादक्षमाचराः देघागुं सतयोजने वदन् वानितमसे जेभिस्ते खुशपिञ्जानीरग्रीवा विलोहिताः देघागुं सहस्रयोजने वदन वानितनमसे नामधिपतयो विशिखा सागरजनाः देघागुं सहस्रयोजने वदन वानितनमसे सैवदार्विता देघागुं सहस्रयोजने वदन वानितनमसे जय तीर्थानि प्रचतिस्कासानि गङ्गिणः देघागुं सहस्रयोजने वदन वानितनमसे जय नेगुपजन्ति पात्रयोजनान् देघागुं सहस्रयोजने वदन वानितनमसे जय तावन्दस्य भूयागुं सुश्रोधराभिदशिरे देघागुं सहस्रयोजने वदन वानितनमसे रौनमायुरेभ्यो जय दिवि जय घां वरेघमिगवः देभ्यो दश प्राचीर दश दक्षिण देभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिमोर्षनो द्वै काञ्जं वैद्रमः नमोऽस्तु तेभ्यो जयेन्द्रिषे जय घां वातिगवः देभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचेर्वाः देभ्यो नमोऽस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्तिमोर्षनो द्वै मे काञ्जं वैद्रमः देभ्यो जय पृथिव्यां जय घामन्नविगवः देभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचेर्वाः मे गाञ्जं वैद नमः ॐ स्वाहा ॐ भवा ॐ भो ॐ अकुं सुष्ठमे रश्मिष्ठमे दाविष्ठमे दीपतिष्ठम उपास्मेन्द्रवायवष्ठमे मैत्रावरुणश्चमनास्मिन् प्रतिवसानसमे सुरसमे मन्दे च मे जुलेनगलबन्धाम् समय वैश्वदेवश्चमे ध्रुवश्चमे वैश्वानरसमहेन्द्राग्नश्चमे महावैश्वदेवश्च मद्दीयासमे निष्केवल्यश्चमे सेन्द्राभिदृष्टमे शारदुष्टमे भातृवदश्चमे आर्योजनश्चमे तदेनगलबन्धाम् च मे वायव्यां द्रोणगलश्च मे ग्रावाणश्च मे दिगवणे च मे पूतवृचमाधवनीश्च मे वैरिश्च मे वरैश्च मे स्वगाकारश्च मे तदेनगलबन्धाम् ॐ अग्निश्च मे घर्मश्च